हा पश्यतु कैमरा बंद करो, कैमरा नहीं थे म्यूट कुर्वन्तु कृपया। हा तर्हि अर्थजातयः अर्थः नाम घटादि तेन सह समवेत जाति जातित्वम् इति जाति इति उच्यते अर्थात् घटादि समवेताः घटत्वादि जातयः अर्थात् ये घटेन सह किं भवति अर्थात् तस्य जाति भवति तेन जात्या एव तद् वस्तुतः अर्थः नाम जाति भवति घटः इति वस्तुतः भवन्तः जानन्ति खलु व्यक्ति अनन्तरं जाति इति द्वयं घटः इति एकः घटः इति घटव्यक्ति परन्तु तस्मिन् वर्तमानः धर्मः घटत्वम् इति अस्ति तर्हि तद् घटेन सह समवेतः अस्ति अर्थात् घटस्य घटत्वं घटेन सह समवेतः अस्ति तेन कारणेन किं वदति अर्थजातयः इति घटादि समवेताः घटत्वादि जातयः कथम् अवगन्तुं शक्नोति तस्य बोधकं किं भवति शब्दाकृति निबन्धनाः इति वदन्ति ते सर्वे अर्थजातयः अर्थेन सह यदा गौ इति अर्थः तेन सह समवेतः गोत्वं घटः नाम अर्थः तेन सह समवेतः घटत्वं मनुष्यः इति अर्थः तेन सह समवेतः मनुष्यत्वं एते सर्वे अर्थजातयः एते सर्वे अर्थजातयः एतद् लाघवाय भवति एव तर्हि एते सर्वे अर्थजातयः शब्दाकृति निबन्धनाः इति वदन्ति शब्दाकृति निबन्धनाः अर्थात् एतस्य निबन्धनं नाम बोधकम् अहं पूर्वमेव उक्तवान् निबन्धनमिति तत्र पूर्वमपि एकस्यां कारिकायां निबन्धनम् इति शब्दः आगतः शब्दानिबन्धनम् इति कुत्र आगतमस्ति स्मरन्ति वा एका कारिका आगता खलु इदानीं किमस्ति अर्थप्रवृत्तितत्त्वानां शब्दा एव निबन्धनं निबन्धनमिति वाक्यपदीये बोधकम् इत्यर्थे प्रयुज्यते बोधकम् इत्यर्थे प्रयुज्यते तर्हि तत्र पश्यतु तत्र यथा अर्थजातयः सर्वाः अपि किं भवति शब्दाकृति निबन्धनाः शब्दानां शब्दाकृति घट अर्थात् घटत्वस्य अवबोधनाय घटशब्दः अपेक्षितः अर्थात् शब्दानां घटादि शब्दानाम् आकृतयः अर्थात् घटशब्द शब्दादयः निबन्धनं भवति इति अर्थगतजातीनां तत्र घटत्व पटत्वादीनां बोधनाय किम् आवश्यकमस्ति शब्दाः अपेक्षिताः अन्यथा अवगन्तुं वयं न शक्नुमः तेन कारणेन तदुक्तमस्ति अर्थजातयः सर्वाः अपि शब्द आकृति निबन्धनाः अर्थात् सर्वेषामपि अर्थजातीनाम् अवगमनाय अथवा एते सर्वे शब्दाकृति निबन्धिताः भवन्ति इत्याशयः अर्थात् बोधनस्य बोधकाः भवन्ति इत्यर्थः एतद् शब्दं विना कस्यापि अर्थजातेः अवगमनं न भवति इत्युक्ते पश्यतु अर्थगतजातीनां बोधः शब्दादेव भवति अन्य उपायः नास्ति इत्यर्थः तत्र अन्य उपायः नास्ति तद्विहाय वयम् अवगन्तुं न शक्नुमः तेन किं भवति तथैव तस्मात् तेन कारणेन तस्मात् इत्यर्थः तथैव इत्युक्ते अत्र अर्थः अस्ति तथैव तेन कारणेन इत्यर्थे अत्र तथैव इति प्रयोगः तथैव लोके एषा विद्या इत्युक्ते एतत् व्याकरणशास्त्रम् अथवा एषा व्याकरणविद्या एषा विद्या व्याकरणं लोके सर्वविद्यानां परायणम् इति परायणं भवति इत्यर्थः
परायणं भवति इति अस्माभिः एकं क्रियापदं तत्र अध्याहार्यम् एकं क्रियापदं तत्र अध्याहार्यं तत्र एवं भवति इति एकम् अध्याहार्यं भवति तत्र एषा विद्या तत्र किं भवति परायणम् इति भवति परायणम् इत्युक्ते एकया दृष्ट्या परायणम् इति अपेक्षणीयम् इत्यर्थः परायणं नाम किं स्वघटक पद शक्तिग्रहाय अपेक्षणीयम् इत्यर्थः तत्र पश्यतु अत्र लिखितमस्ति परायणम् इत्युक्ते कः अर्थः स्वघटक पद शक्तिग्रहणाय अपेक्षणीयम् इति कोशवाक्यादीनामपि अवगमनाय किम् आवश्यकम् व्याकरणम् आवश्यकम् यदा एकस्य शब्दस्य अवगमनाय केवलं कोशः पर्याप्तः न एकस्य शब्दस्य अवगमनाय कस्यापि काव्यं पर्याप्तं न शब्दानाम् अवगमनाय किम् आवश्यकं भवति व्याकरणम् आवश्यकं भवति तथैव एषा विद्या व्याकरणविद्या लोके सर्वविद्यानां का सर्वविद्या कोशकाव्यादीनां सर्वविद्यानां किमस्ति परायणं भवति इत्यर्थः परायणं भवति इत्युक्ते कः अर्थः परायणं भवति इत्युक्ते तत्र तत्र विद्यमानानां स्वघटकपदानां शक्तिग्रहाय अपेक्षणीयं भवति शक्तिग्रहः नाम किमस्ति शक्तिग्रहः नाम पदपदार्थयोः सम्बन्धः शक्तिः इति अस्ति शक्तिः नाम किं भवति पदपदार्थयोः सम्बन्धः शक्तिः पदपदार्थयोः सम्बन्धः शक्तिः महाभाष्यं स्मरतु सिद्धे शब्दार्थसम्बन्धे इति अस्ति सिद्धे शब्दार्थसम्बन्धे इति अस्ति पश्यतु तत्र पदमस्ति शक्तमस्ति पदं शक्यमस्ति अर्थः पद पदार्थयोः सम्बन्धः शक्तिः इत्युच्यते शक्तिः इत्युच्यते तत्र पश्यतु तत्र विषयत्रयम् एकं तु पदं किमस्ति शक्तं पदं शक्यः अर्थः एतयोः द्वयोः सम्बन्धः शक्तिः तर्हि पदपदार्थयोः सम्बन्धः अथवा शक्तेः अवगमनं विना किमपि वयम् अवगन्तुं न शक्नुमः तर्हि पदपदार्थयोः अवगमनाय सम्बन्धावगमनाय तदेव शक्तिग्रहः इति वदति शक्तिग्रहम् इति एतत् शक्ति इति एतत् केवलं व्याकरणशास्त्रे इति नास्ति शब्दशक्तिग्रह उपायाः अपि सन्ति शब्दशक्तिप्रकाशिका इति पुस्तकमपि अस्ति तत्र पुनः भिन्न भिन्न यदा शक्तिग्रह उपायाः कारिकावली मध्ये अपि प्रतिपादितमस्ति मुक्तावली कारिकावली मध्ये अपि प्रतिपादितमस्ति तद् तथा भवन्ति यदा ये न्यायशास्त्रं पठन्ति ते अवगन्तुं शक्नुवन्ति तत्र किमस्ति तर्हि एतत् स्वघटकपदशक्तिग्रहाय एतद् आवश्यकं भवति तेन किं भवति अग्रिमम् एक न्यायं लोके अस्ति लोकन्यायः सः कीदृशः लोकन्यायः अस्ति इति पश्यतु लोकावगतसामर्थ्यः शब्दः किं भवति वेदेऽपि बोधकः इति अर्थात् लोकावगतसामर्थ्यः शब्दः अर्थात् लोकाद् अवगतः सामर्थ्यः शब्दः तत् सामर्थ्येन सह यत् शब्दः ज्ञातः वेदेऽपि सः बोधकः भवति इति न्यायात् लोके शब्दशक्तिग्रहस्य व्याकरणाधीनत्वाद् वैदिकशब्दग्रहस्यापि तदधीनत्वमिति श्रुत्यापि तदपेक्षणीयमिति भवति अपवर्गद्वारं व्याकरणम् इति भावः विवरणं करिष्यामि लोके किं न्यायमस्ति लोकावगतसामर्थ्यः शब्दः वेदे अपि बोधकः वेदबोधनाय एषः शब्दः एते शब्दाः लोकाद् अवगताः शब्दाः तद् वेदेऽपि अर्थबोधनाय भवति लोके वेदेऽपि बोधकः भवति
तर्हि तत्र शब्दशक्तिग्रहस्य व्याकरण अधीनत्वम् अस्ति। व्याकरणं विना शब्दशक्तिग्रहः न भवति। तदेव उक्तं शब्दशक्तिग्रहस्य व्याकरण अधीनत्वात् इति। शब्दशक्तिग्रहणाय, शब्दशक्तिग्रहणं नाम पदपदार्थयोः शक्तिग्रहणम् इत्यर्थः। शब्दशक्तिग्रहणाय ग्रहणस्य व्याकरणाधीनत्वात्, तस्य व्याकरणाधीनत्वम् अस्ति, व्याकरणाधीनमस्ति तद्। तेन कारणेन वैदिकशब्दशक्तिग्रहस्यापि यदा लौकिकशक्तिग्रहस्य व्याकरणाधीनत्वम् अस्ति, तद्वत् वैदिकशब्दशक्तिग्रहस्यापि तदधीनत्वं नाम व्याकरण अधीनत्वं, तदधीनत्वं नाम व्याकरणाधीनत्वम् अस्ति इति श्रुत्या अपि तद् अपेक्षणीयम् इति। तदपेक्षणीयं परायणं, तदपेक्षणीयं। किम् अपेक्षणीयं? व्याकरणम् अपेक्षणीयम् इति भवति अपवर्गद्वारम्। एवं व्याकरणम् अपवर्गद्वारं भवति। परम्परया लौकिकशब्दानाम् अध्ययनेन, व्याकरणपठनेन लौकिकशब्दशक्तिग्रहः भवति। कारणं सर्वे अपि अर्थजातयः शब्दाकृतिनिबन्धनाः भवन्ति। सर्वेपि अर्थजातयः सर्वाकृतिबोधकाः भवन्ति, शब्दाकृतिबोधकाः भवन्ति। तेषां शब्दानां शक्तिग्रहाय व्याकरणस्य अध्ययनम् आवश्यकं। तद् लौकिकं प्रयोजनं। तर्हि तेन लौकिक अध्ययनेन, व्याकरणज्ञानेन तत्र किं भवति? वैदिकशब्दानामपि शक्तिग्रहः भवति। वैदिकशब्दानामपि शक्तिग्रहः भवति, तद्बोधनत्वं भवति, तदधीनत्वं भवति इति कृत्वा तद् व्याकरणशास्त्रम् अपेक्षणीयं, व्याकरणशास्त्रं परायणम् इति भवति। व्याकरणशास्त्रम् अपवर्गद्वारम् इत्यर्थः। अर्थात् व्याकरणस्य कथं मोक्षमार्गत्वम् इति आचार्यः अत्र प्रतिपादितवान्। कथं? लौकिक शब्दानुशासनद्वारा वैदिकशब्दशक्तिग्रहः तेन वस्तुतः अपवर्गद्वारं भवति इति आचार्यः एतया कारिकया प्रतिपादयितुम् इच्छन्ति। तावदेव एतस्मिन् विषये वक्तव्यमस्ति। तत्र पुनरेकवारं वयं तस्य अन्वयक्रमं पश्यामः। अन्यथा अहं न पश्यामि किमपि तत्र बहु विवरणं करणीयमिति तत्र न भासते मम। अस्तु, तर्हि पुनरेकवारं तत्र वयम् एतस्य अन्वयक्रमं दृष्ट्वा गच्छामः। यथा सर्वाः अर्थजातयः शब्दाकृतिनिबन्धनाः तथैव लोके एषा विद्या परायणं भवति। तत्र शब्दद्वयं टेक्निकल् अस्ति, तद् भवन्तः अवगन्तव्यम्। एकं तु निबन्धनाः इति शब्दः बोधकाः इत्यर्थः। निबन्धनाः इति शब्दस्य बोधकाः इत्यर्थः। शब्दाकृतिबोधकाः इत्यर्थः। कः शब्दाकृतिबोधकाः? अर्थजातयः इति। द्वितीयं परायणम् इति शब्दः अत्र उक्तमस्ति। परायणम् इति शब्दस्य स्पेक्षणीयम् इत्यर्थः स्वीकरणीयः। अर्थात् लोके एषा विद्या परायणम् इत्युक्ते लोके एषा विद्या सर्वविद्यानामपि परायणम् अपेक्षणीयम् इत्यर्थः इति एतावत् उक्त्वा एषा कारिका, एतां कारिकां वयम् अत्र समापयामः। एकवारं वयं मिलित्वा पठामः, तदनन्तरम् अग्रिमकारिकां प्रति गच्छामः। यथार्थजातयः सर्वा शब्दाकृतिनिबन्धनाः तथैव लोके विद्यानाम् एषा विद्या परायणम्। इदानीं व्याकरणस्य अपरं प्रयोजनं तत्र अग्रे प्रतिपादयति। एतां कारिकां पूर्णं न प्रतिपादयामि अहं, परन्तु अहम् आरम्भं करोमि। एतस्य विवरणं पुनः अग्रे वयं कुर्मः।
पठामः मिलित्वा। अहम् अवतारिकामपि वदामि। इदमाद्यं पदस्थानं इदमाद्यं पदस्थानं सिद्धिसोपानपर्वणाम् सिद्धिसोपानपर्वणा इयं सा मोक्षमाणानाम् इयं सा मोक्षमाणानाम् अजिह्मा इयं सा राजपद्धतिः। मोक्षमाणानाम् अजिह्वा ए, किं प्रचलति रे? मिलित्वा पठतु सम्यक्। इदमाद्यं पदस्थानं इदमाद्यं पदस्थानं सिद्धिसोपानपर्वणाम् सिद्धिसोपानवर्णनाम् इयं सा मोक्षमाणानाम् इयं सा मोक्षमाणानाम् अजिह्मा राजपद्धतिः। अजिह्वा राजपद्धतिः। पश्यतु, एतस्य इदानीं किम् उक्तम् अस्माभिः? व्याकरणं किमर्थम् अपवर्गद्वारम् अस्ति इति गतकारिकायां वयं प्रतिपादितवन्तः। व्याकरणं किमर्थम् अपवर्गद्वारम् अस्ति इति प्रतिपादितम्। तत्र शब्दशक्तिग्रहाय व्याकरणम् आवश्यकम्। शब्दशक्तिग्रहाय व्याकरणम् आवश्यकम्। तेन कारणेन शब्दशक्तिग्रहणं भवति। शब्दशक्तिग्रहणं लौकिकशब्दशक्तिग्रहणं भवति। तदुपयुज्य पुनः तेन कारणेन अग्रे वैदिकशब्दानामपि शक्तिग्रहणं भवति। एवं परम्परया मोक्षद्वारं भवति इति अस्माभिः पूर्वम् उक्तम्। इदानीम् आचार्यः अग्रिमकारिकया एतत् केवलं शब्दशक्तिग्रहापेक्षित्वात् व्याकरणम् अपवर्गद्वारम् इति केवलं न, साक्षात् शब्दब्रह्म साक्षात्कारजनकत्वादपि इति आचार्यः उक्तवन्तः। अग्रिमकारिकायाः एवमस्ति। पश्यतु, अत्र लिखितमस्ति, इदानीं न एवं शक्तिग्रहाय अपेक्षितत्वात् व्याकरणम् अपवर्गद्वारम्। शक्तिग्रहाय अपेक्षितमस्ति व्याकरणं, तेन कारणेन व्याकरणम् अपवर्गद्वारम् इति एवं। किन्तु किमस्ति? साक्षात् शब्द शक्ति साक्षात् शब्द ब्रह्म साक्षात्कारजनकत्वमपि कस्य अस्ति? व्याकरणस्य अस्ति। साक्षात् शब्द ब्रह्म साक्षात्कारत्व साक्षात्कारजनकत्वम् अर्थात् शब्द शब्द ब्रह्म साक्षात्काराय साक्षात्कारस्य जनकत्वं समर्थयति। कुत्र अस्ति? व्याकरणशास्त्रे अस्ति। व्याकरणशास्त्रे अस्ति इति वदति। तर्हि तत्र एतस्य अन्वयक्रमं पश्यामः एकवारम्। इदम् इत्युक्ते इदं व्याकरणशास्त्रम्। सिद्धिसोपानपर्वणाम्। सिद्धि इत्युक्ते मोक्षः। सिद्धि इत्युक्ते कः अर्थः? सिद्धि इत्युक्ते मोक्षः। तर्हि मोक्षसोपानं, मोक्षस्य कृतेपि स्टेप् बै स्टेप् गन्तव्यं भवति। मोक्षः इति एकदिनेन न भवति। मोक्षः इति अद्य मम मोक्षः आवश्यकः इति कृत्वा यदि अहम् आत्महत्यां करोमि तर्हि मोक्षः न भवति। मोक्षः मरणोपरान्तविषयः नास्ति। प्रथमम् अवगन्तव्यम्। मरणोपरान्तः अविषयः नास्ति मोक्षः इति। किमर्थम्? मरणोपरान्तं किं प्राप्नोति इति वयं न जानीमः। मोक्षः इति जीवति प्राप्नोति मोक्षः। तर्हि तदर्थं सोपानानि भवन्ति। एकं तत्र एकदिनेन न भवति। तस्य कृते स्टेप् बै स्टेप् अस्माभिः अग्रे गन्तव्यं भवति। तर्हि मोक्षप्राप्तिपर्यन्तं भिन्न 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 सोपानानि भवन्ति। भवतां यदा 100 सोपानानि आरोढव्यानि इति चिन्तयतु। भवन्तः 100 सोपानानि आरोढव्यं चेत् भवते 1 2 3 4 5 इति गन्तव्यं भवति। एकैक स्टेप् उपरि गन्तव्यं भवति। तर्हि एव 99
तम सोपानमस्ति चेत् व्याकरणं तत्र किमस्ति सिद्धिसोपानपर्वणाम् आद्यम् इति अस्ति व्याकरणम् आद्यमस्ति कस्य सिद्धिसोपानपर्वणाम् इति सिद्धि मोक्षः मोक्षस्य कृते यानि सोपानानि भवन्ति तेषां पर्वाणि भवन्ति तस्य विवरणं करिष्यामि अहं सिद्धिसोपानपर्वणाम् आद्यं पदस्थानं भवति इति अर्थात् प्रथम स्टेप् पदस्थानं नाम किमस्ति प्रथमं पर्व प्रथमं स्थानम् अर्थात् भवन्तः मोक्षकामः अस्ति कामः अस्ति मोक्षमिच्छति अस्तु नाम उत्तमं कार्यं मोक्षं तु सर्वे मोक्षमिच्छन्ति योग्यं भवान् मुमुक्षु अस्ति मुमुक्षु नाम किमस्ति मुमुक्षु नाम यः मोक्षमिच्छति मोक्तुमिच्छति इति मुमुक्षु मुमुक्षु अस्ति तर्हि तस्य मुमुक्षु अस्ति चेत् तस्य प्रथमं किमस्ति प्रस्थानं व्याकरणमस्ति तदेव इदं सिद्धिसोपानपर्वणाम् आद्यं पदस्थानं भवति इति उक्तं सा इयं तादृशी इयं विद्या सा इयम् इत्युक्ते ब्राकेट् मध्ये करणीयम् अस्माभिः विद्या विद्या सा इयं विद्या तादृशी एषा विद्या व्याकरणशास्त्रं मोक्षमाणानां नाम मुमुक्षूणां मोक्षमाणानां नाम यः मोक्षमिच्छन्ति तेषां मोक्षमाणानां नाम मुमुक्षूणां किं भवति अजिह्माराजपद्धतिः नेशनल हाईवे अस्ति राजपद्धतिः अस्ति राजमार्गः अस्ति राजमार्गस्य वैशिष्ट्यं नाम अस्ति किमस्ति अजिह्मा भवति जिह्मा इत्युक्ते कुटिला इत्यर्थः कुटिला यत्र वक्रमार्गेण गच्छति कुटिला महल मध्ये ये मार्गाः भवन्ति तादृशं जिह्मा अजिह्मा राजमार्गः वर्धा रोड मध्ये एव तिष्ठति अजिह्मा राजमार्गः भवति अजिह्मा राजमार्गः इति किं भवति स्ट्रेट् अस्ति अर्थात् पूर्णम् अकुटिला इत्यर्थः अर्थात् इयं विद्या मुमुक्षूणां कृते राजमार्गः अस्ति अकुटिला मार्गः अस्ति इति तद् एवं तावत्पर्यन्तं तस्य असामान्यम् अस्ति राजपद्धतिः अस्ति अजिह्मा राजपद्धति पद्धति इति भवन्तः जानन्ति पद्धति इत्युक्ते मार्गः पद्धति इत्युक्ते मार्गः इति राजमार्गः इति राजपद्धति इति एतस्य किञ्चित् विवरणम् अहं करिष्यामि किञ्चित् अल्पं विवरणम् इतोपि करिष्यामि परन्तु अग्रिमवर्गे करिष्यामि अहं किञ्चित् इदानीं समयः जातः तर्हि वयम् अत्र तिष्ठामः पुनरेकवारम् एतस्य अन्वयक्रमं पश्यामः इदं सिद्धिसोपानपर्वणाम् आद्यं पदस्थानं भवति इति अन्वयः करणीयः भवति सा इयं विद्या मोक्षमाणानाम् अजिह्मा राजपद्धतिः अस्ति इति एतावत्पर्यन्तम् अस्ति तद् रेकार्डिङ्ग् भवति